अण् इति भवति चेत् आदिवृद्धि माहेन्द्र आ यस्येति च इति अकारलोपः माहेन्द्र आ माहेन्द्र इति भवति तर्हि माहेन्द्रम् इति प्रयोगः भवति माहेन्द्रम् इति भवति सुप्रत्यये अमादेशे पूर्वरूपे माहेन्द्रम् इति अग्रिमं किमस्ति छप् प्रत्ययः भवति चेत् कथं भवति छप् प्रत्ययः भवति चेत् कथं भवति छप् प्रत्ययः भवति चेत् ई आदेशः भवति छप् प्रत्ययस्य ईय आदेशः छप् प्रत्ययस्य ईय आदेशः छप् प्रत्ययस्य ईय आदेशः भवति चेत् किं भवति महेन्द्र महेन्द्र छ महेन्द्र छ महेन्द्र ईय महेन्द्रियम् एवं रूपत्रयं महेन्द्रियं माहे खप्रत्यये माहे महेन्द्रियं अण् प्रत्यये माहेन्द्रं छ प्रत्यये महेन्द्रियम् सोमाट्यन् इति सोमाट्यन् इति सोमाट्यन् इति सोमात् ट्यन् ट्यन् प्रत्ययः सोमात् इदानीं पर्यन्तं ये प्रत्ययाः आगताः इति एकवारं सूचीं कृत्वा स्थापयतु तर्हि अन्ततः गत्वा कति प्रत्ययाः आगताः इति वयं द्रष्टुं शक्नुमः ट्यन् इति प्रत्ययः ट्यन् सोमशब्दात् ट्यन् टकारस्य इत्संज्ञालोपः नकारस्य इत्संज्ञालोपः य इति अवशिष्यते तर्हि एकैकस्य इत्संज्ञकवर्णस्य लाभः अस्ति केवलम् आचार्यः किञ्चित् कौतुकेन ट्यन् ट्यन् ट्युन् इत्यादिकं न स्थापितवान् अस्ति तर्हि एकैकस्य तत्र व्यवस्था अस्ति तद् व्यवस्था निमित्तमेव कृतमस्ति अन्यथा फिन् इति कृतं फिन् इति कृतम् एतत् कृतं तत् कृतं तर्हि तस्य एकैकस्य स्वरविषयः स्त्रीप्रत्ययान्तः इति भिन्न कारणानि भवन्ति अनुबन्धानां सर्वेषामपि अनुबन्धानां तत्र लक्षणं किमपि कार्यमस्ति लक्ष्यमस्ति तर्हि अत्र पश्यतु उदाहरणं तत्र सोमशब्दात् सोमः देवता सोमः देवता अस्य सोमः देवता अस्य इत्यर्थे सोमशब्दात् ट्यन् टकारस्य संज्ञा नकारस्य संज्ञा सोमय नत्वं नित् अस्ति तेन कारणेन आदिवृद्धि सौमय यस्येति च इति अकारलोपः सौम्य सौम्य सुप्रत्ययमादेशे पूर्वरूपे सौम्यम् इति रूपं सौम्यं हविः सोमदेवतायै यद् हवि अस्ति अनन्तरं टित्वमस्ति अत्र टित्वमस्ति इति कृत्वा एतस्य स्त्रीलिङ्गे टित्वात् ङीप् इति अस्ति तत्र देवतार्थे सौम्यमिति देवता भिन्ने अर्थे तत्र सोमशब्दात् किं भवति ङीप् भवति तत्र कथमस्ति स्त्रीलिङ्गे सौमी इति शब्दः तत्र किं भवति मूलशब्दः सौम्य सौम्यशब्दः भवति सौम्यशब्दात् किं भवति ऋचः सोमः देवता ऋचः अस्याः कोऽपि ऋक्मन्त्रः तस्य देवता अस्ति सोमः हवि नास्ति ऋक् अस्ति सोमः देवता ऋचः अस्य इत्यर्थे सोमशब्दात्
ट्यन् प्रत्ययः तु भवत्येव तर्हि सौम्य इति पर्यन्तं भवति सौम्य तस्मात् किं भवति ङीप् प्रत्ययः स्त्रीलिङ्गवाची शब्दः सौम्य इति प्रातिपदिकं तस्मात् टिट्ठाणन्द्वय सच् दग्नच् मात्रच् तयप् ठक् ठञ् कञ् पुरपः इति सूत्रेण किं भवति तत्र ङीप् प्रत्ययः भवति ङीप् तर्हि सौम्य ङीप् टित् अस्ति खलु अत्र पश्यतु अत्र प्रत्यये ट्यन् इति वदतु ट्यन् तद् टकारः इत् अस्ति टित् इति कारणेन अस्माभिः किं ज्ञातम् अत्र ङीप् प्रत्ययः भवति है न टित् कारणेन अत्र ङीप् टिट्ठाणञ् तर्हि सौम्य ई इति भवति सौम्य ई तत्र हलस्तद्धितस्य इति सूत्रम् हलस्तद्धितस्य इति सूत्रेण किं भवति स्त्रीप्रत्ययप्रकरणे इदं सूत्रम् आगतमस्ति हलस्तद्धितस्य इति सूत्रम् हलस्तद्धितस्य इति सूत्रेण तत्रत्य यकारस्य लोपः भवति सौम्य इति शब्दस्य यकारस्य लोपः भवति केन सूत्रेण हलस्तद्धितस्य इति सूत्रेण लोपः तर्हि किं भवति सौम ई सौमी इति भवति तो सौम्य ङीप् यस्य च इति अकारलोपः तर्हि सौम्य ङी ईप् ई हलस्तद्धितस्य इति यकारलोपः सौम ई सौमी सुप्रत्यये लोपे सुप्रत्यये हल् दीर्घास्तुतिस्य प्रयुक्तं हल् इति लोपे किं भवति सौमी इति सौमी तदेव सौमीऋक् इति उक्तम् आचार्यः सौमीऋक् सोमो देवता अस्येति विग्रहः टित्वस्य प्रयोजनमाह टित्वाङीप् इति सौमीति सोमो देवता अस्य ऋचः इति विग्रहः ङीपि हलस्तद्धितस्य इति यलोपः सर्वं मनोरमायामस्ति सर्वविवरणं तत्र अस्ति सोमो देवता अस्य इति विग्रहः ङीपि हलस्तद्धितस्य इति यकारलोपः अग्रिमं सूत्रं वायुवृतु पितृषसो यत् वायुवृतु पितृषसो यत् वायु वायु ऋतु वायु शब्दः ऋतु शब्दः वायु किं किमस्ति पुनः पितृषसः वायुवृतु पितृषसः यत् इति द्विपदं सूत्रं वायुश्च ऋतुश्च पिता च उषश्च इति वायुवृतु पितृषः इति तस्मात् इति वायुवृतु पितृषसः इति तस्य विग्रहः किं किमस्ति वायु ऋतु पितृ उषस् एभ्यः सास्य देवता इत्यर्थे यत् प्रत्ययः स्यात् इति सूत्रार्थः पश्यतु अत्र वायु ऋतु पितृ उषस् एभ्यः यत् इत्यर्थः मनोरमा यत् इत्यर्थः यत् प्रत्ययः भवति के शब्दाः वायु शब्दः ऋतु शब्दः पितृ शब्दः उषस् प्रक्रिया पश्यामः किं किं रूपमस्ति तत्र तत्र रूपद्वयम् अत्र उक्तम् अनन्तरम् इतोपि एकं सूत्रमस्ति तदनन्तरम् अपररूपाणि भवन्ति वायव्यम् एवं ऋतव्यम् इति अस्ति वायव्यम् ऋतव्यम् इति वायव्यम् इत्यत्र वायुः देवता अस्य वायुः देवता अस्य इति वायुः देवता अस्य इति विग्रहे
वायु शब्दात् यत् प्रत्ययः वायु यत् तकारस्य लोपः वायु य वायु य और गुणः गुणः और गुणः वायो य अवादेशः वान्तो इ प्रत्यय वान्तो इ प्रत्यय इति सूत्रेण किं भवति अवादेशः तर्हि वायव य वायव य वायव्य सुप्रत्ययमादेशे पूर्वरूपे वायव्यम् इति रूपम् एवमेव ऋतव्यम् इति द्रष्टव्यम् ऋतु यत् तकारलोपे ऋतु या और गुणः इति गुणे ऋतो या वान्तो इ प्रत्यये इति सूत्रेण अवादेशे ऋतव या ऋतव्य सुप्रत्यये अमादेशे पूर्वरूपे ऋतव्यम् अग्रिमं सूत्रं भिन्न प्रकरणस्य अस्ति सप्तमाध्यायस्य चतुर्थपादस्य सूत्रमस्ति प्रकरणं यदा भिन्नं भवति तदा एकवारं पश्यतु कारण अन्य सर्वं समानं चलति चतुर्थाध्याये द्वितीयपादे वयम् इदानीं स्मः अष्टाध्यायी परन्तु मध्ये मध्ये कुत्रचित् प्रक्रियानिमित्तम् अन्येषां सूत्राणामपि अपेक्षा भवति तदर्थम् आचार्यः इदानीं सप्तमाध्यायस्य चतुर्थपादस्य 27तमं सूत्रम् अत्र आनीतवान् किमस्ति रीङ् ऋतः इति द्विपदं सूत्रं रीङ् ऋतः रीङ् इति आदेशः ऋत् इति स्थानि रीङ् ऋतः ऋत् स्थानि आदेशः रीङ् केवलम् अत्र द्वयमेव निर्दिष्टमस्ति अन्य सर्वम् अनुवर्तनीयमस्ति अस्माभिः च्वौ इति अनुवर्तते च्वौ च्वौ कृभ्वु अस्ति योगे सम्पद्य कर्तरि च्वौ चौ इति अनुवर्तते अकृत् सार्वधातुकयोः इति अनुवर्तते अकृत् सार्वधातुकयोः इति अनुवर्तते किं किम् अनुवर्तते च्वौ इति अनुवर्तते अकृत् सार्वधातुकौ इति अनुवर्तते इ इति अनुवर्तते अंगस्य अधिकृतं ऋता विशिष्यते तदन्तविधिः अयं इ किङिति इति सूत्रात् इ इति अनुवर्तते मनोरमां पश्यतु अयंग इ किङिति इति सूत्रात् इ इति अनुवर्तते अकृत् सार्वधातुकयोः इति सूत्रात् अकृत् सार्वधातुकयोः इति च्वौ च इति सूत्रात् च्वौ इति च अनुवर्तते तर्हि तदेवं पूर्ण अनुवृत्तिं स्वीकृत्य सूत्रार्थः उच्यते किम् अस्ति सूत्रार्थः उच्यते तत्र सूत्रस्य अर्थः कः अकृत् यकारे असार्वधातुके यकारे चौ च परे ऋदन्त अंकस्य रीङ् आदेशः स्यात् ऋकारान्तस्य अंकस्य पितृशब्दः ऋकारान्त अंकवाची शब्दः पितृ इति शब्दस्य अन्तिमवर्णः कः ऋ तर्हि ऋतः ह्रस्वऋकारस्य ऋतः किं भवति रीङ् आदेशः भवति ऋतः स्थाने रीङ् इति आदेशः भवति कदा कदा अस्ति इति कदा भवति तद् तत्र उक्तं किम् अकृत् यकारे अर्थात् कृत् भिन्ने यकारे परे कृत् भिन्ने कृदन्तय कृत् प्रत्यय न भवति कृत् भिन्ने यकारे परे असार्वधातुके यकारे परे सार्वधातुक न असार्वधातुके यकारे परे
चौ प्रत्यये परे च किं किमस्ति कृद्भिन्न यकारे परे असार्वधातुके यकारे परे सार्वधातुक भिन्न यकारे परे चौ प्रत्यये परे च ऋतः रीङ् आदेशः स्यात् ऋतः ऋतन्ताङ्गस्य रीङ् आदेशः स्यात् अत्र वयं पश्यामः ऋतन्ताङ्गस्य रीङ् आदेशः भवति पितृ देवता अस्य इति विग्रहवाक्यं पितृ देवता अस्य पितृ इति ऋकारान्त शब्दः वाय् वृदु पितृषसो यत् इति सूत्रेण यत् प्रत्ययः पितृ यत् तकारस्य लोपः पितृ या पितृ पितरः देवता इति अस्ति पितृ न पितरः देवता पिता पितरौ पितरः पितर पिता पितरौ पितरः पितरः देवता इति अस्ति तर्हि पितृ या तर्हि ऋकारस्य स्थाने रीङ् आदेशः ङकारः इति भवति ङकारः इति भवति तर्हि री इति अवशिष्यते तर्हि पित री अत्र यकारः परे अस्ति सः यकारः कीदृशः कृद्भिन्न यकारः अस्ति अत्र तद्धित यकारः कृति यकारः नास्ति कः यकारः तद्धित यकारः अस्ति सो तद्धित यकारे परे किं भवति अपोदिरी तर्हि पित्रीया पित्रीया ईकारस्य लोपः यस्य इति च इति तर्हि पित्र या पित्र्य पित्र्यम् इति सुप्रत्यये अमादेशे पूर्वरूपे पित्र्यम् इति पित्र्यम् इति रूपं भवति एवं पित्र्यम् तदनन्तरम् अन्तिमं तत्र अस्ति उषस्यम् उषस्यम् इति रूपमस्ति उषस्यम् उषस्यम् इत्युक्ते किमस्ति विग्रहवाक्यं किं भवति उषः देवता अस्य उषा देवता अस्य इति विग्रहे उषः देवता अस्य इति विग्रहे उष शब्दात् उषस् इति शब्दः यत् प्रत्ययः उषस् या उषस् या उषस्य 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 सुप्रत्यये अमादेशे पूर्वरूपे उषस्यम् इति उषस्यम् इति रूपं भवति तत्र तावदेव अस्ति इदानीं सार्धसप्तवादनम् अभवत् वयम् अत्र इदानीं